द्रष्टुमभ्यावतोरणम् उपगम्यावरेद्रामं नमस्यो भगवानुषिः राम राम महाबाहो श्रुतुभ्यं सनातनम् येन सर्वानरेवच्च समरेभ्यैषसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनम् उत्तमम् लक्ष्मीमन्त्रं त्वमुदन्तं देवासुरनमस्कृतम् पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको एष तेजस्वी लक्ष्मीभावनः एष देवासुरगणां लोकान् माति तपस्विभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः अहेन्द्रो धनचत्वारो यमः सोमो यमाङ्गदिः पितरो सहस्राध्यायेऽस्मिनो मरुतो मनुः वायुरग्निः प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्यः सूर्यः पूजा वस्तिमान् सुवर्णशतशोभानो हिरण्यरेता दिवाकरः हरिदस्व सहस्राब्दी सप्तशब्दे मरीचिमान् संपुष्टश्रामाताण्डहंसुमान् हिरण्यगर्भशिशिरसपनो भास्करो रविः अग्निगर्भो वज्रे पुत्रः शङ्करशिशुनाशनः व्योमनाथस्तमो वेदी विद्युदुष्टामपारकः गणऋषिरूपां नित्यो विन्द्यवीति प्रवङ्गमः आदवीमण्डले मृत्यो पिङ्गलः सर्वतापनः कविर्विश्वो महातेजो रक्तसम्भवोद्भवः तप्तचामी आदित्यं प्रेषयामि समुपागमते सर्वे तेन मवतावते तस्य दृशो